िस वयनमेतसारम्भयम् पुनः सुनिय पुनः गणेकिम् सच्छं दासा सच्छसयि सच्छन्दो इति स्फुटमनोरथं मा दृशवचनमात्रसारम् स्वशकम् कुरुष्व निजगुणगणैः सत्यम् दासानाम् सत्यसधा स्वच्छन्दः कालपवकोपतरलो मानुयिजा इति सायरम् तरियुमनो पत्यमितुमम् अच्छुयपयपयु कमसुमः आलप्लवक इव तरलो मारुतिजातिरिति सागरं तरितुमनाः प्रार्थये त्वा काङ्क्षितपदपद्म क्षमस्व मम कापेयम् अच्छुयविषय कन्तम् भवन्नभावत्तभुत्तज्झन्तम् जननीतयनन्धयं विह मम्बुद्धरि यो न सेवसु पच्छम् अच्युतविषयाक्रान्तम् अवार्नवावर्त भ्रमिनिमज्झन्तम् जननीस्तनन्दयमिव माम् उद्धृत्य सेवस्व स्वयम् पथ्यम् मम यखम् हिन्हा हि काकिवि अतन्नायम् कारेसु निप्पियमम अरयासि सिरोकि अच्युय क्रडखे हिं कर्ममयकर्म तप्तम सुखमृगतृष्णापि कापि कारयस्व निर्वृतम् माम् करकाशिशिधै अच्युत कटाक्षैः तुह चिन्तन विमुहानम् दिप्तिविसानम् वधम् सनायु मोयेन्तो अमियमुहानम् पियमम् अच्युय भक्तान निव चिन्तनविमुखानां इव दर्शनान् मोचयन् इव माम् अच्युतभक्तानां नयनासारम् इसमेलिय महनिके सुई तनपडि मे सुय पडिग्ग हे सु पलुटियम् अमियनि हिम्मिव अच्छुय तावे सु तुमं मे निम्ममं महय्ययम् विषमिलितमधुनिवेषु प्रतिग्रहेषु प्रलुटितम् अमृतनिधौ इव अच्युत स्थापयत्वयि निर्ममम् मम हृदयम् निच्छम् इमम् निखिवने निखिव नमन्त सच्छ निहिसारिच्छे पवहन्त नगपहाचर ुहचने नित्यस्मिन् कृपणे निक्षिपनमसत्यनिधिसदृक्षौ प्रबहन् नख प्रभाचर प्रशमित प्रणम सञ्ज्वरौ तव चरणौ ये विजयि अच्छुयन रक्तसिमम् ओचकुसायरघोस् सायरपुलिनं सायर मे तारिसं तुहवयनम् शरणाघत इति जणिते जनवादेवि यत्य चुतन रक्षसि माम् भवेत् खलु सागरदोषः सागरफुलिने तादृशं तव वचनम् निक्षित्तो निवुणेहि तु मम्मिनाह कारुणि ये किं ते तट्टूनपि ये मे नयसच्च नय सच्च हरसु अप्पान परम् दिक्षितो स्मि छाघति मे पुदयत्वाय नत दृष्ट्वा प्रियान् निवृतं नगसत्य भरस्वात्मनो परम् नय सच्छपक्कनानिय कलिय किलाय भमणिय कुमारम् वनिवो ओच्छन्त चोपन बहुम् मन्तियन भिन्नभियम् न त सत्यपक्कनानीथ खलित निज कुमारम् इव भविष्यत्यौवनवधो वरैव माम्लभस्व मन्त्रिजन विज्ञापितम् कियखितः कियकेसरी वेयन्तायरियवेङ्कटेश विरयियम् सुहयम् अच्छुयस यम् सियय कियेषु सोहयु सम गुणम् इयक इतक्चिय केसरी बेयं वे तायरिय वेंखटे सबिरययं सुहयं अच्चुय सययं तहियय हिय सिद्धान्ताचार्य वेङ्कटेश विरचितम् सुबघम् अच्युतशतकम् हृदय हृदयेषु शोभताम् समग्रगुणम् इति श्री अच्युतशतकम् समाप्तम् कवितार्किकसिंहाय कल्याण गुणशालिने श्रीमते वेङ्कटेशाय वेदान्त तदभ्रवे नमः